सुपञ्चाक्षरस्तोत्रं नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय मन्दाकिनीसलिलचन्दनचर्चिताय नन्दीश्वरप्रमदनादमहेश्वराय मन्दामुख्य बहुपुष्पसुपूजिताय तस्मै मकाराय नमः शिवाय शिवाय गौरीवदनारविन्द सूर्याय दक्षाध्वरनाशकाय श्रीनीलकण्ठाय वृषध्वजाय तस्मै सिकाराय नमः शिवाय वसिष्ठकुम्भोद्धवगौतमादिमुनीन्द्रदेवार्चितशेखराय नरलोचनाय तस्मै वकाराय नमः शिवाय यक्षस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै अकाराय नमः शिवाय पञ्चाक्षरमिदं पुण्यं यः पतेच्च वसन्निधो शिवलोकमवाप्नोति शिवेन सह